अस्तु यथाक्रमं वयं प्रार्थना श्लोकैः आरभामहे। ओम वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। अस्तु सर्वेभ्यः स्वागतम् अस्मिन् वर्गे। अहं किञ्चित् गत कक्षायाः पाठं पुनः प्रदर्शयामि, तदनन्तरं वयम् अद्यतन विषयान् प्रविशामः। अत्र अस्तु अहं दृश्यं संविभाजयामि। यथा अहं पूर्वम् उक्तवान् कंशम् अत्र एवमस्ति bit.ly ask malati 1 इत्यत्र गत्वा भवन्तः सञ्चिकां प्रति गन्तुं शक्नुवन्ति। अत्र सञ्चिका अस्ति क्लास् रिसोर्सेस्, अत्र वयं गच्छामः। अत्र गत्वा क्लास् मेटीरियल्स् अत्र अहं स्थापितवान्, व्यञ्जनसन्धयः इति भवन्तः जानन्ति। अत्र प्रत्येकं व्यञ्जनसन्धेः नाम, निमित्तं, पूर्वनिमित्तं, परनिमित्तं किं, स्थानी कः, कार्यं किम् इत्युक्ते आदेशः वा आगमः वा लोपः वा, उदाहरणम्, अपि च टिप्पण्यः, विशेषांशाः अत्र लिख्यन्ते। एवम् अत्र वयं दृष्टवन्तः ज्यष्ट्व चर्त्व श्चुत्व अष्टुत्व छत्व एवं दश सन्धयः अस्माभिः दृष्टाः सन्ति। तदनन्तरम् इतोपि सन्धिद्वयम् अस्ति, सत्त्वसन्धिः तुगागमसन्धिः इति, तदपि अहं किञ्चित् स्थापितवान् अत्र। अस्तु मञ्जुषा द्रष्टुं न शक्नोमि, भवान् प्रेषित किल? आम् अस्तु अत्र अस्तु अस्तु महोदय। अहम् आम् आम् अत्र यदि भवान् एतस्मिन् गणे अस्ति, आस्क् मालती 1 गूगल् ग्रूप्स् अस्ति, तर्हि द्रष्टुं शक्नोति। नो चेत् चिन्ता मास्तु, अहं कक्षायाः अनन्तरं किञ्चित् विवरणं प्रेषयामि। धन्यवादः। अस्तु एतद् सर्वं वयं दृष्टवन्तः, अभ्यासान् अपि कृतवन्तः। कृपया भवन्तः तत्र पञ्चमः पाठः अथवा षष्ठः पाठः वा न स्मरामि, परन्तु अस्माकं शिक्षापुस्तके सर्वेषां व्यञ्जनसन्धीनां मिश्रित अभ्यासः अस्ति, तद् कृपया कुर्वन्तु। वयं गतकक्षायाम् अपि किञ्चित् कृतवन्तः, यत् किमपि अवशिष्यते तत् कृपया समापयन्तु। अस्तु अग्रे अपि वयं पुनः व्यञ्जनसन्धेः अभ्यासं कुर्मः, परन्तु इदानीम् एतावत् पर्यन्तं पर्याप्तम्। इदानीं वयं नूतनम् एकं विषयं प्रविशामः। तत्र नूतनः विषयः नाम, इतोपि अद्य वयम् एकेन लौकिकन्यायेन कक्षाम् आरभामहे। लौकिकन्यायस्य नाम अन्धपङ्गुन्यायः इति, अन्धपङ्गुन्यायः। भवन्तः जानन्ति अन्धः नाम किं, पङ्गुः नाम किम्। अन्धः यः द्रष्टुं न शक्नोति, पङ्गुः यः पादाभ्यां चलितुं न शक्नोति,
अंधः पंगुः येषः न्यायः तु इदानीम् अंधः द्रष्टुं न शक्नोति पंगुः चलितुं न शक्नोति परन्तु ते परस्परं साहाय्यं कृत्वा कार्यं साधयतः इति अर्थः अंधः पंगुं तस्य बाहुभ्यां धरति अथवा नयति एवं पंगुः न चलति अंधः चलति परन्तु अंधः न पश्यति तथापि पंगुः पश्यति पंगुः द्रष्टुं शक्नोति पंगुः वदति अस्तु एवं गच्छ अत्र गच्छ तत्र गच्छ एवं सः वक्तुं शक्नोति अतः परस्पर साहाय्येन तयोः उभयोः अपि लक्ष्यम् अथवा कार्यं साधयितुं शक्नुतः इति एतेषु सन्दर्भेषु एतस्य लौकिकन्यायस्य उपयोगः भवति इति अस्तु इदानीं वयं किं कुर्मः एकां कथां पठामः यस्याम् अन्धपङ्गुन्यायः इत्यस्य किं वर्णनं क्रियते अस्तु अत्र एका कथा अस्ति एकनिमिषम् भवन्तः द्रष्टुं शक्नुवन्ति इति चिन्तयामि इदानीम् अस्तु इदानीं सन्दीप् महोदयः भवान् कियत् पर्यन्तं स्थातुं शक्नोति सार्ध सार्ध नाम त्रिंशत् निमिषाः अस्तु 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 तर्हि कृपया भवान् एतां कथां पठति वा अस्तु वाक्य चतुष्टयं वा कृपया वदामि पठामि एतं प्रसङ्गं सावधानं पठत अल्बर्ट् ऐन्स्टैन् ऐन्स्टैन् महोदयः इति किञ्चित् सिद्धान्तं प्रतिष्ठापितवान् एतस्य सिद्धान्तस्य अवगमने भौतिकशास्त्रस्य ज्ञानम् अत्यन्तम् आवश्यकं भवति वस्तुतः भौतिकशास्त्रज्ञानम् अपि एषः सिद्धान्तः दूरवगम एव अत्र भौतिकशास्त्रज्ञानाम् अपि भौतिकशास्त्रज्ञानां क्षमतां भौतिकशास्त्रज्ञानाम् अपि एषः सिद्धान्तः दूरवगम एव ऐन्स्टैनः एतं सिद्धान्तम् आविष्कृत्य कांश्चित भौतिकशास्त्रज्ञान् सविस्तरं बोधितवान् इतोपि पठामि अस्तु अत्र भवान् सरलसंस्कृतेन एतेषां अनुवादं कर्तुं शक्नोति वा अल्बर्ट् ऐन्स्टैन् महोदय आसीत् सः वैज्ञानिकः आसीत् तेन रिलेटिव् थियरि इति सिद्धान्तं रचितम् एतस्य सिद्धान्तस्य अवगमने नाम बोधनाय वा पठने भौतिकशास्त्रस्य ज्ञानम् अत्यन्तम् आवश्यकं भवति अत्यन्तं सुलभं भवति अत्यन्तं आवश्यकं भवति वस्तुतः भौतिकशास्त्रज्ञानाम् अपि एषः सिद्धान्त दूरवगमन एव दूरवगमः अत्र सन्धि दृश्यते परञ्च का सन्धि अस्ति इति किञ्चित् पश्यामः दूरवगमः दुःखेन अवगन्तुं शक्यः न न न दुःखेन इति नास्ति सत्यम् अस्तु दुःखेन दुःखेन अवगम्यते सत्यं सत्यं दूरेण इत्युक्ते किञ्चित् कष्टेन अवगन्तुं शक्यते तेन एतेन सिद्धान्तेन तस्य अवगमनं नाम सरलतया भवति इति तस्य आशयः अहं चिन्तितवान्
वस्तुतः भौतिक शास्त्र ज्ञानमपि इत्युक्ते अत्र भौतिक शास्त्रम अस्ति परंतु भौतिक शास्त्रस्य अपेक्षया एषः सिद्धान्तः रिलेटिविटी सिद्धान्तः अवगन्तुं किं यस क्लेशः जनयति एवं तथा किमपि ऐन्स्टैनः एतं सिद्धान्तम् आविष्कृत्य इत्युक्ते प्रकटीकृत्य वा शोधयित्वा काङ्क्षितभौतिकशास्त्रज्ञान् सविस्तरं बोधितवान् भौतिकशास्त्रज्ञान ज्ञान हा ज्ञान सविस्तरं बोधितवान् एतेन सिद्धान्तेन सविस्तरं बोधितवान् तावत् अस्तु अस्तु उत्तमं धन्यवादः संदीप महोदय अत्र अन्येषां केषाञ्चन प्रश्नाः सन्ति वा अत्र एतेषु वाक्येषु प्रश्नाः सन्ति वा अस्तु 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 क्षम्यताम् अस्तु प्रतिध्वनिः बहु आगच्छति शारदा महोदय कृपया समीकरोतु अत्र आम् यत् भवती उक्तवती तत् सम्यक् अहमपि प्रमादं कृतवान् अत्र भौतिकशास्त्रज्ञानां भौतिकशास्त्रज्ञः ये भौतिकशास्त्रं जानन्ति इत्युक्ते फिसिसिस्ट्स् इति वक्तुं शक्नुमः भौतिकशास्त्र षष्टि बहुवचनमस्ति ज्ञानां कृते अपि इति चिन्तयामि तेभ्यः अपि इति आशयः अत्र भौतिकशास्त्रज्ञानां कृते अपि एषः सिद्धान्तः दुरवगमः एव ते अपि एतत् शास्त्रं ज्ञातुं कष्टम् अनुभवन्ति इति तात्पर्यम् अस्तु अस्तु ऐन्स्टैनः एतं सिद्धान्तम् आविष्कृत्य आम् यथा सन्दीप् महोदयः उक्तवान् प्रकटीकृत्य भौतिकशास्त्रान् शास्त्रज्ञान् प्रति सविस्तरं बोधितवान् सः बोधितवान् तस्मिन् सन्दर्भे किमपि अभवत् किम् इति इदानीं पश्यामः इदानीं हेमा महोदय भवती कृपया अग्रिमवाक्यचतुष्टयं कृपया एवं चेत् एतं सिद्धान्तं कथम् अवगमयामि परन्तु तैः सह सिद्धान्तः न अवगत एव कैः सह सिद्धान्तः न अवगतः भौतिकशास्त्रज्ञैः भौतिकशास्त्रज्ञैः सह सिद्धान्तः न अवगतमेव एवं चेत् एतं सिद्धान्तं कथम् अवगमयामि इति सः नितरां चिन्तितः अभवत् कदाचित् तस्य मनसि विशिष्टं किमपि उदाहरणं स्फुरितं सः चिन्तितवान् यत् यदि एतेन उदाहरणेन अहं पाठयामि तर्हि नूनं सर्वे तं सिद्धान्तं ज्ञातुं शक्नुयुः इति ततः स कञ्चित् तावत् पर्याप्तं महोदय इदानीं भवती एतस्य अर्थं वक्तुं शक्नोति वा संस्कृतेन अथवा आङ्ग्लभाषायाम् अपि चिन्ता मास्तु प्रयत्नं करोमि महोदय भौतिकशास्त्रज्ञैः सिद्धान्तः अवगतं न ये चिन्तायां मग्नः सोचति स्म कथं येषाम् अवगमयामि इति तर्हि तस्य मनसि किञ्चित् विशिष्टम् उदाहरणं स्फुरितं सः चिन्तितवान् येन उदाहरणेन अहं पाठयितुं प्रयत्नं करोमि तर्हि सर्वे सिद्धान्तं ज्ञातुं शक्नुयुः इति
सो चिन्तितवान् उत्तमम् उत्तमम् अत्र कथम् अवगमयानि इति न तु अवगमयामि अत्र अवगमयानि हौ टु हौ हौ शल लोट् लकार अत्र आङ्ग्लभाषायां वाट् एम् ऐ टु डु हौ एम् ऐ टु टीच् दम् इति वदामः किल तस्मिन् अर्थे अत्र प्रयुज्यते अहं किं करवाणि वाट् एम् ऐ टु अस्तु उत्तमम् इदानीम् अग्रे वेङ्कटरामन् महोदय भवान् कृपया वाक्यचतुष्टयं पठतु वेङ्कटरामन् महोदय भवान् श्रोतुं शक्नोति वा अहं ततः सः कञ्चित् छात्रगणम् आहूय तत्पुरतः षट् घण्टात्रयं व्याख्यानम् अकरोत् अन्ते च पृष्टवान् इदानीं भवद्भिः एषः सिद्धान्तः अवगतः खलु इति छात्राणाम् आहूय हि तत्पुरतः अग्रे घण्टात्रयं व्याख्यानम् अकरोत् बोधयति त्रि घण्टे समयः बोधयति अनन्तरं पृच्छति इदानीम् अवगच्छति वा उत्तम अग्रे अपि कृपया पठतु अहं पठामि आम् वेङ्कटरमण महोदय भवानेव इतोपि एकं वाक्यम् आम् शारदा महोदय एकनिमिषं भवान् पठतु तदनन्तरं शारदा महोदय पठतु कञ्चित् छात्रः किञ्चित् धैर्येण उक्तवान् भो महोदय भवान् सम्यगेव बोधितवान् तथापि यदि भवान् इतोपि किञ्चित् सरलीकृत्य बोधयेत् तर्हि अवश्यं वयम् अवगन्तुं शक्नुयामः इति अस्तु तदापि यदि भवान् किञ्चित् छात्रः यदपि भवान् बोधयति वयम् अवगच्छामः किञ्चित् अग्रे अपि स्वल्पं विवरणं ददाति सन्तोषेण वयम् अवगन्तुं शक्नुमः इति वदति उत्तमम् उत्तमं सुलभेन अवगन्तुं शक्नुमः इति अस्तु उत्तमं उत्तमम् इदानीं शारदा महोदय भवती कानिचन वाक्यानि कृपया पठतु तदा अयिनस्टायिनः व्हाट् इस् द मीनिंग् ऑफ अयिनस्टायिनः नाम एव ऐन्स्टैन् ऐन्स्टैन् इत्यस्य ओ ऐन्स्टैन् ओ सोरि सोरि यत् तदा ऐन्स्टैन् ऐन्स्टैन् नायिनः अवदत् यदि अहम् इतोपि सरलीकरोमि तर्हि मम सिद्धान्तस्य का गतिः भवेत् भवेत् एतद्विषये स्पष्टप्रति कर्तये काचित् कथां श्रावयामि शृणुत इति
सो अहम सुलभं करोमि चेत् मम तात्पर्यं अवगन्तुं न शक्यते अतः उदाहरणे अहम् एकं कथां श्रावयामि इति उक्तवान् अस्तु उत्तमम् अग्रे ततः ऐन्स्टीनायन उवाच ऐन्स्टीनायन उवाच सन्धि ओके एकनिमिषम् इतोपि बृहत् करोमि एकनिमिषम् कश्चन अन्तः मार्गे केनचित् पङ्कुना मिलितः परस्परं परिचय यथा जातः तथा अन्तःपङ्कुम् अवदत् अहं भवन्तं मम कन्देन वहामि अहं भवतः पादयोः कार्यं निर्वहामि भवान् मम नेत्रयोः कार्यं करोतु इति तावत् पर्याप्तम् एतस्य अर्थः कः कश्चित् अन्तः पङ्कुना मिलितः परिचयं जातम् अन्तःपङ्कु आगतत् अहं कन्देन वहामि अहं भवतः पादयोः कार्यं निर्वहामि अहं नेत्रयोः कार्यं करोमि त्वं पादयोः कार्यं करोतु इति अस्तु अत्र परस्परं वयं आवां कार्यं कर्तुं शक्नुवः उत्तमं बहु सम्यक् उत्तमम् आवां कार्यं साधयाव इति एवं साधयाव इति ते योजनां कल्पयन्ति कल्पयतः अस्तु उत्तमम् इदानीं कः अनुराधा महोदय भवती कृपया अग्रे नयतु पङ्गुः अङ्गीकृतवान् तौ सानन्दम् अटितवन्तौ मार्गे पङ्गुः किञ्चित् उपाहारगृहं दृष्टवान् तदा तयोर्मध्ये एषः संवादः प्रवृत्तः पङ्गुः भो मित्र अत्र उपाहारगृहम् अस्ति गत्वा दुग्धं पिबाव अन्धः वदति साधु किन्तु ममायन् प्रश्नः अस्ति किं नाम दुग्धं पर्याप्तं वा इतोपि वाक्यद्वयं पठतु पङ्गुः अवदत् दुग्धं नाम श्वेतवर्णं किञ्चन पेयम् अन्धः अहं जलं पिबामि अतः पेयम् इत्युक्ते किमिति जानामि परन्तु श्वेतवर्णम् इत्युक्तं तत् किम् अस्तु उत्तमम् अस्तु भवती वदति वा पुनः वदति वा एतेन किम् उच्यते इति संस्कृते वयं न वदामि ओ एवं वा अस्तु अस्तु परन्तु भवती अवगच्छति किल अत्र सम्यक् अवगच्छामि अस्तु अस्तु द्वौ सम्भाषितवन्तौ न
That's the thing, it will take forever. Dvau sambhashitavantav atitavantav kinchit upahara griham hotel restaurant drishtavantav panguha avadat tatra gachayiti andaha gachati dugdam bayam pibavaha iti padati panguhu dugdam iti namakim iti andaha vadati andaha prishtati panguhu vadati andaha vadati aham jalam janami parantu dugdam kim iti aham na janami shvetavarnam ityukte tadkim iti api prishtati. उत्तमम् उत्तमम् अस्तु भवती बहु सुलभतया उक्तवती बहु सम्यक् अस्तु धन्यवादः अन्येषां कोऽपि प्रश्नः अस्ति वा एतस्मिन् भागे सुलभम् इति चिन्तयामि अस्तु इदानीम् अग्रे किं प्रचलति इति पश्यामः भाग्या महोदय भवती कृपया पठतु पङ्गुः यत् हंसपिच्छस्य सदृशम् अन्धः मम शिरस्त्रेण पिच्छानि सन्ति पिच्छानि इत्युक्ते फेदर्स् फेदर्स् सत्यं शिरस्त्राणि तत्स्पर्शेन तत्स्पर्शेन अहं जान सॉरी शिरस्त्राणेन या या मम शिरस्त्राणे पिच्छानि सन्ति तत्स्पर्शेन अहं जानामि यत् पिच्छं नाम किमिति तदस्तु हंस इत्युक्तं तत् हंस इत्युक्तं तत् किं हंस इत्युक्ते किम् इति पृच्छति पङ्गुः हंसः नाम कश्चन पक्षी यस्य ग्रीवा वक्रा वर्तते अन्धः प्रातः अन्धः प्रातःकाले यस्य ग्रीवा वक्रा वर्तते एतस्य कः अर्थः ग्रीवा इत्युक्ते नेक् वक्रा इत्युक्ते ट्विस्टेड् रैट् ट्विस्टेड् कर्व्ड् इति कर्व्ड् मोर् देन् ट्विस्टेड् अन्धः अन्धः वदति प्रातःकाले अहं पक्षिणां कूजनं शृणोमि ग्रीवा तु ममापि अस्ति तत्र किं नाम वक्रत्वं तदा पङ्गुः किञ्चित् विचारं कृत्वा अन्धस्य हस्तं गृहीत्वा तं वक्रीकृत्य तस्यैव द्वितीयेन हस्तेन वक्रहस्तं स्पर्शयन् अवोचत् एतदस्ति वक्रत्वम् इति तदा अन्धः आनन्देन वक्रहस्तं स्पृशन् उक्तवान् इदानीम् अहं जानामि दुग्धं नाम एतादृशम् इति बेक् टु स्क्वेर् वन् आम् आम् सत्यम् आम् अस्तु एवं दुग्धं नाम किम् इति बोधयितुं पङ्गुः आम् पङ्गुः एकमेकम् उदाहरणं सादृश्यरूपेण किमपि वदति अन्ते तु अस्तु प्रथमं दुग्धं नाम जलं पेयं श्वेतवर्णं हंसः हंसस्य पुच्छम् आम् सत्यं हंसस्य किम् अत्र हंसस्य पिच्छं नाम
हंसः नाम किम् ग्रीवा वक्रा वर्तते तर्हि वक्रत्वं नाम किम् अस्तु एवम् अन्ते सः चिन्तयति एवं हस्तः यथा अहं तु हंसः हंसः किम् इति पृच्छामि किन्तु एषः वक्रहस्तं दर्शितवान् Actually, the, in English, the ending of the story is how can somebody drink a thing so big like that, he will ask. Here it is not mentioned. See, look at that picture. Yeah. Look at that picture. Look at that picture. He's showing that twisted hand. He thinks, you know, the man has to drink that. If he drinks that, how will he survive? That is how we have heard the joke in Tamil. Mm. एवमेवम् अस्तु अस्तु उत्तमम् उत्तमम् इदानीं अस्तु दुग्धं नाम एतादृशम् इति इदानीं हेमा महोदय भवती कृपया समापयतु तात्पर्यम् एतदस्ति यत् अन्धम् उद्दिश्य श्वेतवर्णः ज्ञापयितुं न शक्यः अतः तादृशः प्रयत्नः न करणीयः करणीयः इति तत् साधु खलु इदम् उच्यते भगवद्गीतायां श्रीकृष्णेन न बुद्धिभेदं जनयेदज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् अस्तु तात्पर्यः इति अन्धम् उद्दिश्य ऐ मीन् बियाण्ड् अ सर्टन् लिमिट् यु काण्ट् एक्स्प्लेन् थिङ्ग्स् टु ए ब्लैण्ड् मेन् सो दट् टैप् आफ़् एन् एफर्ट् शुड् नाट् बि मेड् अट् आल् सो द ब्लैण्ड् केन् बि फिसिकल् ब्लैण्ड्नेस् आल्सो एस् वेल् एस् इण्टलेक्चुवल् ब्लैण्ड्नेस् आल्सो एस् ऐ मीन् आफ् कोर्स् ऐ एम् नाट् एबल् टु एक्स्प्लेन् दिस् श्लोकं वेरि वेल् न बुद्धिभेदं जनयेद् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् यक्तः समाचरन् सो समबडि शुड् थ्रो मोर् लैट् आन् इट् थैंक यू अस्तु अस्तु उत्तमम् अत्र मम एकः प्रश्नः अस्ति अन्धम् उद्दिश्य श्वेतवर्णः ज्ञापयितुं न शक्यः श्वेत talking about colors to a blind person colors to a blind person yeah na na gnapayitum na shakya gnapayitum na shakya gunatmakam asti kalu gunatmakam asti parimanatmakam nasti gunatmakam asti qualitative asti kalu it's an abstract noun why it is a color it's an abstract thing how can you explain that to सत्यं सत्यं परन्तु मम अत्र श्वेतवर्णं ज्ञापयितुं न शक्यम् इति वा अथवा अस्तु न श्वेतवर्णः शक्यः श्वेतवर् सि दिस् इस् इन् पासिव् वाय्स् अस्तु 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 तर्हि अत्र ज्ञापयितुम् इत्यस्य अत्र कर्मपदं नास्ति वा श्वेतवर्णं ज्ञापयितुम् इति नास्ति वा श्वेतवर्णः ज्ञापयितुं न शक्यः अस्तु अस्तु ज्ञातुं श्वेतवर्णः ज्ञातुं न शक्यः अहं चिन्तितवान् अस्तु अहं पाठं ज्ञापयामि इति वा एवं वाक्यं भवति अस्तु ज्ञापयामि इत्युक्ते पाठयामि इति अर्थः एव किल इत्युक्ते बोधयामि तथा पाठं बोधयामि श्वेतवर्णं बोधयामि अथवा ज्ञापयामि इति मम मनसि आसीत् अस्तु एवं
प्रश्नः योग्यः एव योग्यः प्रश्नः I thought Pratama Vibhakti, the Sikta Pratyayam sentences that Yogya Prashna, Mahodaya, Yogya Prashna. Shweta Varnam, Nyapa Yutum iti bhave. Chakyaha iti asti, kalu. Karmani madhye tu na drushtate. Yada karmani madhye asi chet, shaktaha iti bhavati, kalu. Shaktaha atava shakyate. Shakyate va shaktaha. Parancha atra shakyaha iti asti. What is this usage, shakyaha? Shakyaha tu tat kim yat nyat tatha pratyaha iti chintayami. Astu, astu, uttama. Sandeep Mahodaya idanim bhavata gamyata kila. Am Mahodaya. Astu, astu. Astu, dhanyavada sarvebhyah. Sarvebhyah. Astu, Sandeep Mahodaya bahu dhanyavadaha. बहु संतोषः अपि अस्माकं सर्वेषां बहु धन्यवादः किमर्थं धन्यवादः मम संतोषस्य मह्यमपि संतोषस्य विषयः खलु मम अग्रजा च अनुजा सत्यं काश्मीर they are feeling the class very good. They are extremely happy about the class. I wanted to thank the Rohini and the Varalakshmi. Wanted to convey there. They are very much interested. Astu. Namaste, dhanyavadah, sarve. Thank you. Astu. Atra idanim vayam etasya shlokasya. Once again, suppose you say Andam Uddishya, Kenapi Shweta Varnaha Nyapayitum Na Shakyaha. That is what it means. Kenapi, by anybody. Yeah. That is how that you get Shweta Varnaha Na Shakyaha. Prathama, that is how you get the Prathama. Passive voice. Okay. That Kenapi is hidden there. Yeah. By passive anybody, voice. It is very difficult. It's passive voice. This is Nyapayitum. That is how it comes. Kenapi Shweta Varnaha Nyapayitum Na Shakyaha. That is how it should. It is. Astu, astu. Uttamam astu. Dhanyavada. Idanim Karatalanam Kurmaha. Yema Mahodayaya. Bahu Saralataya Sa Tavati. Idanim Shlokasya Tatparyam Kim Iti Kinchite Pashyamaha. अस्तु एतादृशानां श्लोकानां अन्वयं अन्वयरचनां वयम् अग्रे अभ्यासरूपेण कुर्मः इदानीम् अहं किञ्चित् झटिति वदामि अत्र अस्तु भवन्तः वदन्तु अत्र क्रियापदानि कानि एतस्मिन् श्लोके क्रियापदानि कानि जनयेत् जनयेत् समाचरन् इति शत्रुप्रत्ययरूपं शत्रुप्रत्ययं जनयेत् जोषयेत् जोषयेत् इत्युक्ते किं encourage तथा एव तदेव एकनिमिषम् अत्र जोश् जोश् इन् हिन्दी आम् सत्यम् अत्र जो किं प्रेरणा तथा अस्तु जोषयेत् नाम टु इन्स्पायर् टु आं तथा अस्तु इदानीं जनयेत् जोषयेत् इति इदानीं कास् उत्तमम् उत्तमम् इदानीं वयं किं कुर्मः अन्वयरचनार्थं वाक्यद्वयं किं तत्र
वाक्य विभागं कुर्मः वी विल स्प्लिट द श्लोक इंटू सेपरेट सेंटेंसेस प्रथमं वाक्यमस्ति प्रथमा पंक्तिः द्वितीयं वाक्यमस्ति द्वितीया पंक्तिः एवं चिन्तयामः ओ तथा नास्ति न बुद्धि वेदं जनयेत् या दैट्स करेक्ट सत्यम् अस्तु इदानीं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसंगिनां जोषयेत् स्वरूप अस्तु अत्र कोऽपि अत्र कर्ता तु न कर्ता तु न दत्तः अस्ति न दत्तः परन्तु कर्ता अत्र विद्वान् इत्यपि कोऽपि अथवा विद्वान् अज्ञानान् अज्ञानां बुद्धिभेदं कर्मसंगिनाम् अज्ञानां बुद्धिभेदं न जनयेत् अज्ञानां अस्तु कर्मसंगिनाम् अज्ञानां कीदृशानाम् अज्ञानाम् इत्युक्ते कर्मसंगिनां कर्मसंगिनाम् इत्युक्ते कर्मसु ये रताः सन्ति ये कर्मसु मग्नाः सन्ति हू आर् डूयिङ्ग् द वर्क् हू आर् इन्वाल्व्ड् इन् द वर्क् अज्ञानां बट् आर् इग्नोरेण्ट् इति चिन्तयितुं शक्नुमः कर्मसङ्गिनाम् अज्ञानां बुद्धिभेदं न जनयेत् बुद्धिभेदम् इत्युक्ते कन्फ्यूशन् अथवा डिफरेन्स् इन् ओपिनियन् बुद्धिभेदम् इत्युक्ते डिफरेण्ट् थाट् तथा न जनयेत् डु नाट् कास् इन् देम् इत्युक्ते to people who are doing their own work, even though they are ignorant, just let them be. Do not confuse them. Evam prathamasya vakyasya tatparyam. Dvitiyasya vakyasya tu joshayet sarvakarmani vidvan yukta samacharan. Vidvan joshayet. Vidvan prerayet. The vidvan should, instead of telling people what to do, विद्वान् जोषयेत् युक्तः युक्तः कर्माणि समाचरन् युक्तः अस्तु विद्वान् समाचरन् युक्तः he should be engaged in action and like encourage other students. Actually this is in the context of karma yoga, right? This is in the context of karma yoga where basically the gist is that you should not get attached to the results of actions, right? To so in, that you should have this Ishvara samarpana buddhi and Ishvara prasada buddhi as far as action is concerned. But what this is saying is but when you're talking to people who are not aware of this, right, don't confuse them by telling them not to be attached to, not to get engaged or not really engaged, but to be completely taken away by action, right, or attached to the results of action. You continue to engage yourself in action and encourage others to be involved in doing action. You in the sense with one, they do that. Let the other people who don't know about this, who are not aware of this, don't confuse them by saying you should do actions like this without, being attached to results and things like that. Don't confuse them by saying things like that. Actually, here this Joshayet Sarva Karmani, you can either take the karmani as
Pratama Vibhakti plural or Dvitiya Vibhakti plural, then the meaning also may slightly change. See, no, when you take it as Joshet Sarvakarmani, Vidwan Yuktaha Samacharan, Vidwan Joshet, Sarvakarmani Yuktaha Samacharan. At that time, it means he himself observing all the work, Sarvakarmani. Otherwise, Joshet Sarvakarmani, he should encourage all the work by acting in the proper manner. Yuktaha Samacharan. See, this Karmani could be either the Vidwan himself is doing the action or he is encouraging the acts of others. So here he is engaging the Ajnanina. Yeah. He is encouraging those people that in the Vidya Vibhakti. To do action. By himself being engaged. Samachar, yeah. Yuktaha Samacharan, right? Samacharan. Satyam. Yuktaha Samacharan Vidwan. Observing the appropriate the Vidwan Karmani Joshayet Astu. Tarhi Saha this don't know, this also seems to be preaching through practice instead of just confusing other people by words. Evam api bhavet. Vidwan yuktaha samacharan joshayet karmani through the karmani iti chintayitum shaknuma. Astu. Astu. Atra kim uchyate. Na buddhi bedam janayet. Third chapter. Chapter. Karma two. Yoga. Astu. No, I don't remember. I think we can, it has the number on that other. Na buddhi. Enlightened man should not create disturbance in the beliefs of the ignorant who are attached to work. Working while himself remaining diligent, he should make them do all the duties. He should make them do all the duties. Joshayet should encourage. Inspire them to perform. Astu. Yevam. Atra. Mahodaya. If I understand it correctly, there are people who are attached to the duties and they sincerely or blindly do the things. But don't cause confusion in them. And if you just tell something to distract their attention, they may stop doing that. So don't do that. But you, sir, yourself set example to make them follow. Is it the meaning? Satyam. Tadeva. There's a small joke I'd like to share. It seems a man went and asked a millipede, which of your legs are you putting first? The millipede got confused, I believe. It was going on walking, but the minute somebody asked it, which leg are you putting first, it got confused. The same way people, you know, who are just by rote, they are doing the work. Don't confuse them more by asking questions or something like that. This is just a joke I've read long back. I just remembered. Thank you. Uttamam, dhanyavadaha. Bahu yuktam. Vachanam. Danyavada. Atra etasmin pate stulaksharahi mudditani visarga sandhi yuktani padani santi. Visarga sandhi yuktani padani evam panguh kinchit panguhu plus kinchit kaschana kaha plus chana evam
आवरणे सन्धिविभागः अपि दर्शितः अस्ति सन्धिविभागः अपि अस्तु इदानीं अहं किञ्चित् विसर्गसन्धीनाम् आपाततः अथवा स्थूलतया परिचयं कारयामि किञ्चित् अत्र भवन्तः द्रष्टुं शक्नुवन्ति किम् अत्र एकनिमिषं किमर्थमेव आदिमात् गच्छामः दुरवगमः एव इति दुरवगम एव इति अभवत् तथा एव अवगतः एव अवगत एव इति अभवत् चिन्तितः अभवत् चिन्तितोऽभवत् इति भवद्भिः एषः भवद्भिरेषः भवद्भिरेषः इति अभवत् भोः महोदय भो महोदय इतः अपि इतोपि गतिः भवेत् गतिर्भवेत् ऐन्स्टैनः उवाच ऐन्स्टैन उवाच अत्र अर्जुन उवाच इति वयं पठितवन्तः तथा जातस्तदा जातः प्लस् तदा अन्धः प्लस् पङ्गुम् अन्धः पङ्गुम् एतदहं पुनन्तरं वदामि एतद् किम् अस्ति इति अनन्तरं वदामि तयोः मध्ये तयोर्मध्ये एषः संवादः एष संवादः कः चन कश्चन पङ्गुः किञ्चित् पङ्गुः किञ्चित् एवम् अन्धः आनन्देन अन्ध आनन्देन इति अस्तु अत्र विसर्गसन्धीनाम् उदाहरणानि सन्ति इदानीं किञ्चित् अहं वदामि विसर्गसन्धिः नाम किं विसर्गसन्धिः वयं पूर्वम् अस्तु स्वरसन्धिः इति अस्मिन् स्तरे न पठितवन्तः परन्तु स्वरसन्धिः नाम स्वर प्लस् स्वर इति व्यञ्जनसन्धिः नाम व्यञ्जन प्लस् व्यञ्जन अथवा व्यञ्जन प्लस् स्वर अथवा स्वर प्लस् व्यञ्जन तथा व्यञ्जनसन्धिः इति भवति विसर्गसन्धिः नाम किं विसर्गसन्धिः नाम अत्र अहम् एवं लिखामि अत्र एवं लिखामि विसर्गसन्धिः नाम विसर्गः अस्ति विसर्गः अस्ति विसर्गात् पूर्वम् अत्र विसर्गात् पूर्वं किं भवेत् विसर्गात् पूर्वं सर्वे वर्णाः भवेयुः वा किं भवितुमर्हति विसर्गात् पूर्वं अच् एव भवति सम्यक् अच् इति नाम स्वराः स्वराः एव भवेयुः व्यञ्जनम् इति विसर्गात् पूर्वं भवितुं न शक्नोति व्यञ्जनम् इति तत्र यु केनाट् हाव् अत्र विसर्गात् पूर्वं स्वरः एव तदनन्तरमेव विसर्गः विसर्जनीयः इति उच्यते So you say the vowel and you exhale. That is the actual visarga. Vastutaha visargaha visarga ityasya kaha arthaha kopi janativa visargaha namakim. Sakshat arthaha, literal meaning. I'm not saying this colon or whatever. Visargaha namakim. Tyaga. Tyagaha. Tyagaha. Discarding uttamam atra that visarjanam comes from that satyam satyam visarjanam nama giving away iti athava expelling tatha artha asmin sandarbhe visargah nama yate
visrishtaha asti, that which is expelled, that which is given out, or that which is expelled iti chintayitum shaknumaha. Swarat anantaram, that which is discarded. Parantu atra, the breath is what is coming out. The breath. The name Ramaha iti vayam vadamaha. Tatra ha iti varnaha asti. Parantu evam visargaha tu varnaha nasti. Idanim yata vayam purvam vyanjana sandhi nam samaye vayam drishtavantaha. Anuswaraha asti. Tatra anuswaraha asti. Makaraha asti. Makaraha asti. Anayoho bedaha asti. Iti aham uktavan. There is a difference. Idanim tu janaha tavatna palayanti parantu prachineshu kaleshu prayaha janaha spashtam uccharitavantaha. Tatha eva hakarasya visargasya cha bedaha asti. Idanim yadavayam ramaha iti vadamaha vastutaha that Ramaha yaha visargaha asti, it is just an expellation of the air after you pronounce the swara. Ramah iti vayam vadamaha. So it is just a continuation of the swara iti chintayitum shaknumaha. Parantu hakaraha varnaha asti. Ataha ramaha iti prayaha binnaha binnaritya uchariyate. Ataha hakaraha visargaha anayoho bedaha asti. Uchcharana bedaha asti. Ataha swaraha asti. After you expel the swara, the remaining comes out as visarga. Iti chintayitum shaknumaha. Tad anantaram kimapi bhavet. Kimapi bhavet. Swaraha athava yanjanani. Kimapi bhavet. Danim udaharanam arjunaha uvacha evam. Arjunaha banam dharati. Evam tatra visargat param yatkimapi bhavitum arhati. Evam. Astu. Ataha visarga sandhihi nama yatra purva nimittam. Atra purva nimittam iti chintayantu. Visargahatu stani iti chintayantu. Evam chintayamaha chete purva nimittam swaraha eva. Purva nimittam. Yadi purva nimittam niyameshu santi. If there are rules for the nimittam, purva nimittam, then it only has to be a swara. Purva nimittam has to be swara. Sthani tu visargaha eva. Apicha paranimittam kimapi bhavet. Paranimittam kimapi bhavet. Atra pancha bedaha santi. Stulataya pancha bedaha santi. Itopi santi. Parantu asmakam starasya nimittam tavat paryaptam. Prathamam asti lopaha. Visargasya lopaha. Evam arjunaha uvacha. Arjuna uvacha iti bhavati. Pratamaha sandhihi evam bhavati. Tadanantaram sarve sandayaha adeshaha. Adeshaha eva. Atra agamaha iti atra nasti. Adeshaha. Pratamaha adeshah asti. Kim? Astu. Aham evam na patayayam. I should not teach it like this. Because the Paniniya krama is a little different. Parantu aham badami. Kim tad tad. Pratamaha adeshah asti ukaraha. Vayam puram patitavantaha. Shivaha aham. Visargasya sthane ukaraha adesha rupena agachati shivoham shivoham iti.
there is an avagraha chinnam asti atra, so the thing that you see avagraha chinnam asti atra katam uttankaitam shaknomi itina janami, but yes like symbol that you see avagraha chinnam uchar tasya ucharanam na bhavati tat chinnam na uchariyate, it is only there as a reference that this is that the A has been merged with the O. If you type the S in English, it will come, right? Astu. It comes. Yavam. Shivaha aham atra vastutaha kim bhavati visargasya sthane shivu iti bhavati aham. उकार अकारयोः स्थाने एकः आदेशः गुणसन्धिः शिवोहम् इति भवति. शिवोहम् उकारः प्रथमः आदेशः, द्वितीयः आदेशः रेपः. रेपः किमर्थं रेपः न रकारः नास्ति इति सर्वम् अस्तु व्याकरण Niyamaha, it is just an oddity of Sanskritam grammar. You can also call it Rakaraha, Parantu Prayaha Janaha Repaha Ityeva Vadanti. Astra Atra Udaharanam Kim. Atreva Stikila Kim Bhavat Bihi Yeshaha. Glanihi bhavati, glanir bhavati. Uttamam, glanihi bhavati. Glanihi bhavati, glanir bhavati. Uttamam. Repaha adesha rupena atragachati. Glanihi ityasanstane glanir bhavati iti. Tritiyaha adesha asti. भवन्तः ऊहितुं शक्नुवन्ति वा इतोपि किम् अस्ति, किं भवेत्? तृतीयः अस्ति सकारादेशः इति. अहम् अत्र आस्टरिस्क् स्थापयामि यतः वस्तुतः पाणिनीयक्रमे एण्ड् ईवन् इन् जनरल् संस्कृतं नेचुरल् संस्कृतं देर् इस् actually the sakara gets replaced with visarga, not the other way around. Atah pratamam sakara asti tad anantaram visarga agachati, parantu idanim asmakam saulabhyartham reverse direction gachama. Nami namaha te. Namaste. Namaste. Evam bhavati. Etasmad anantaram इतोपि सन्धयः प्रवर्तन्ते, प्रवर्तेरन् दे मे हेपन्. अहं कथं वदामि एतद्? नमः नमः षष्ठः इति चिन्तयामः. नमस् षष्ठः तदनन्तरम् अत्र ष्टुत्वं ष्टुत्वसन्धिः प्रवर्तते, एवं नमःषष्ठः इति भवति. नमःषष्ठः इति भवति. नमःषष्ठः एवं एवम् इतोपि सन्धयः प्रवर्तेरन् इदानीं नमः अस्तु शान्तिः शान्तिः अत्र शान्तिस् शान्तिः पुनः तत्र स्तुत्वं शान्तिस् शान्तिः शान्तिः एवं
शांति शांति एवं तथा भवति परंतु प्रथमं सकारादेशः एव अनन्तरं किं भवति अनन्तरं इतोपि एकम् अस्ति अस्तु अत्र तु तत् अनन्तरम् अहं वदामि अनन्तरं In that, go to the PDF. In that, on top there is one. There on the top right, anda pangum. Satyam. Atra etade katam vadami iti astu. Atra itopi adesha dvayam asti. Pratamam asti tasya nama vismritavan. Astu, pratamam evam karomi. Upadmaniyaha iti ekam asti. Upadmaniyah adesha rupena agachati. This upadmaniyah is what is printed using this inverted semicircle like thing. Tata katam uchariyate iti chete pavargaha anantaram paranimittena agachati chete tarhi visargasya fa evam andaf panguhu. Iti andaf panguhu astu evam tatra uchcharana uchcharane nyayate andaf panguhu iti saha fa iti etvayam vadamaha saha upadmaniyah iti uchyate अत्र एकः आदेशः अस्ति अपि च इतोपि एकः अस्ति तत् कथं तस्य नाम अहं विस्मृतवान् अहं दृष्ट्वा वदामि परन्तु यत्र अस्तु पवर्गः परनिमित्तम् अपि च इतोपि कवर्गः परनिमित्तम् अस्ति चेत् इदानीं काकः कृष्णः काकः कृष्णः तत्र किमपि वदामः किल काकः तत्र हकारः एव काकः कृष्णः सः पिकः द नेक्स्ट् लैन् कम्स् लैक् दट् काकः कृष्णः पिकः तु उपद्मानीयः यतः पवर्गः पिकः इति पवर्गः अस्ति अतः पिकफ् पिकः इति भवति परन्तु काकः कृष्णः इति तस्यापि एकं नाम अस्ति अहं पुस्तके दृष्ट्वा वदामि प्रायः उभौ अस्माकं पुस्तके न स्तः परन्तु अहं वदामि फार् कम्प्लीट्नेस् सेक् अहं वदामि अस्माकं पुस्तके तु लोपः अस्ति उकारादेशः अस्ति रेफादेशः अस्ति सकारादेशः अस्ति अस्तु सकारादेशः इति यदि अहं वैयाकरणानां पुरतः वदामि ते तु बहु कोपं प्राप्नुवन्ति अतः तथा न उच्यते एक्चुलि दर् इस् नो सकारादेश इट् इस् दट् दि विसर्ग इस् बीङ्ग् रीप्लेस्ड् द विसर्ग इस् रीप्लेसिङ्ग् द सकार वस्तुतः पाणिनीयक्रमे वयं पठामः चेत् द इनिशियलि इट् इस् सकार देन् इट् बिकम्स् विसर्ग परन्तु जिह्वामूल्यः उत्तमम् एवम् आदेशाः भवन्ति कदा कदा भवति इति चेत् परनिमित्तं पूर्वनिमित्तम् अवलम्ब्य डिपेण्डिङ्ग् आन् परनिमित्तं पूर्वनिमित्तं दीस् डिफ्रेण्ट् रूल्स् टेक् प्लेस् अस्तु अद्य किञ्चित् शीघ्रं समापयामः
अत्र एव समापयामः. अग्रिमे वर्गे प्रत्येकं सन्धौ कदा भवति इति वयं पश्यामः. अस्तु, अद्य एतेन स्थगयामः. अहं मङ्गलश्लोकं वदामि, तदनन्तरं प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु. अस्तु, तत्पूर्वम् एका सूचना. अस्माकं शिक्षापरीक्षा जान्वरी मासे भवति इति अखिला महोदया उक्तवती. तदर्थं सा इदानीं आयोजनं करोति. शी इस् अरेञ्जिङ्ग् द एक्साम्. अतः सा पृष्टवती अस्माकं कक्षायां ये ये छात्राः जान्वरी मासे शिक्षापरीक्षां लेखितुम् इच्छन्ति तेषां नामानि कृपया सङ्गृह्णीमः इति सा उक्तवती. अतः अहम् अस्माकं गणे एकं सन्देशं प्रेषयामि. कृपया ये जनाः जान्वरी मासे परीक्षां लेखितुम् इच्छन्ति कृपया वदन्तु. अहम् अखिला महोदयायै प्रेषयामि, विवरणानि प्रेषयामि. अस्तु, मङ्गलश्लोकं वदामि. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ओं श्रीगुरुभ्यो नमः. हरिः ओम्. अस्तु, अत्रापि पूर्णमदः पूर्णमिदम् इति, पूर्णमदः पूर्णमिदं, पूर्णमदः पूर्णमिदम् इति वदामः तत्र उपद्मानीयः इति. अस्तु, अधः इत्यस्य कः अर्थः इति कोऽपि जानाति वा? अधः बिलो, राइट्? दट् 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 अधः शब्दः. यथा वयं यथा वयं एषः इति वदामः, परन्तु अयम् इति इतोपि एकः शब्दः अस्ति किल. अयम् इत्युक्ते अपि दिस्, एषः अपि दिस्. तथा इयम्, एषा, इदम्, एतत् इति तथा रूपाणि सन्ति. तथा एव फार् दट् तत् इति वदामः, अथवा सः सा तत्, सः सा तत् इत्यनयोः स्थाने असौ असौ अधः इति. एवं दट् इट् इस् अ प्राचीनभाषे भाषायां प्राचीने कालेषु तस्य प्रयोगः बहु आसीत्. देर् इस् अ डिफ्रेन्स् इन् मीनिङ्ग् बिट्वीन् तत् अण्ड् असौ, तत् अण्ड् अधः. जस्ट् लैक् दर् इस् अन् अदर् डिफ्रेन्स् इन् मीनिङ्ग् बिट्वीन् इदम् अण्ड् एतत्. ईवन् दो वि ट्रीट् दम् लैक् सिनोनिम्स्, देर् आर् सटल् डिफ्रेन्सेस् इन् मीनिङ्ग्. तद् इतोपि एकस्मिन् वर्गे वयं पठामः. अस्तु, others only I think we came adu in Tamil, I feel. Bhavet, bhavet. Even in Telugu, even in Telugu there is adi, adi and idi. Oh. I have one question, not related, but this could, no, this usage of could, how could it be done, how to translate that, how could it good be done? गुड्. एकम् उदाहरणं भवती वदति वा? हौ कुड् दिस् बि डन्? अस्तु, कथम् एतत् करणीयम् अथवा कर्तुं शक्येत, हौ तत्र विधिलिङ्ग् लकारः अथवा किम् अनियर् प्रत्ययः द्वयमपि तस्मिन् अर्थे प्रयुज्यते. न अनियर् अस्तु,
in sambhashanam we predominantly use it for kim vidhi vidhi vidyarthe as must be done tatha parantu stavya taniyar pratyayoho sambhavana artha artha api asti it can also mean possibility parantu we have learned one thing when we were young. There is a story of somebody putting their hand in the ant ant hole, and the ant is biting him and it is asking him, mama vivare karam nikshipati chet kadam tushnim syam. How can I keep quiet if you put your finger in my hole? Kadam tushnim syam asti. That syam, that word is there in that. I remember only this sentence. So I think she's asking something similar to this. Yeah. What she's asking is that Syam. Syam is Vidiling. How actually the sentence is he could have possibly won the game. That is the sentence. He could have possibly won the game. Saha Jayam Prapnuyat iti astu. Jayam Prapnuyat itukte. So the vidiling actually does not have a tense associated with it. It is just possibility. Possibility. Jayam prapnuyat ityukte, he could have won in the past, in the future, in the present, etat sarvam. Parantu, if you want to be more specific about the tense, tarhi, he could have won iti bhutakale, saha jayam praptavan syat. He could have won tata vaktum shaknumaha. That is the usage of ktavatu and shatru and shatra and pavishyat shatra. You can use them in the sense of could have tatra tata. Oh, okay. I learned something today. Okay. Uttama. Saha praptavan syat. Saha gatavan syat. He could have left. He may have left. Tata. Okay. The usage I said was also something similar to the same. In the same manner. Okay. Only this line I remembered. Nothing I remember. Only this line and just now I remembered. Yes, Shyam is in first person, right? The first person. That ant is asking. Yeah. Why are you biting me? Why will I keep quiet? When you put your hand in my hole, how will I keep quiet? How should I? Kadam tushnim syam. Only that much I remember this sentence. Mm-hmm. Thank you. This usage of vatu as an adjective here. That is not a registered. Now I understand. Angla bhashayam api tatra have iti asti kila auxiliary verb. So that is not an actual verb. I have done. Tatra done eva verb iti chintayamaha. Parantu have done. Tatra have iti auxiliary verb. I could have done. Tatra could api auxiliary verb. So in these cases, you can use the tavatu and so on. That is the Sanskritam way of using the auxiliary verb. Evam chintayitam shaknumah. Thank you, Mahadev. Thank you, Hemaji. So vastutah ekam pustakam asti. I think V.S. Apte, iti practical English Sanskrit, something, English Sanskrit, English Sanskrit composition, iti chintayami, pustakasya, shirshaka. That dictionary person, the same person? No. Vaman Shivaram Apte. Oh, astu, tarhi. Yeah, he's the same, V.S. Apte only, Vaman Shivaram Apte. Astu. Astu, tatra etadrishaha prayogaha dattaha santi. Given an English construction, how will you idiomatically translate it to Sanskritam? Iti evam tatha drishtum shaknavanti bhavata. I will show the book in the next class. Okay. Thank you. Astu. Thank you. Dhanyavada mahoday. Dhanyavada. Shubhadinam, shubharatri. Dhanyavada mahoday. Dhanyavada.